ॐ गणानां त्वा त्वा गणानां गणानां त्वा गणपतिं गणपतिं त्वा गणानां गणानां त्वा गणपतिं त्वा गणपतिं गणपतिं त्वा त्वा गणपतिगुं हवामहे हवामहे गणपतिं त्वा त्वा गणपतिगुं हवामहे गणपतिगुं हवामहे हवामहे गणपतिं गणपतिगुं हवामहे कविं कविगुं हवामहे गणपतिं गणपतिगुं हवामहे कविं गणपतिमिति गणपतिं हवामहे कविं कविगुं हवामहे हवामहे कविं कवीनां कवीनां कविगुं हवामहे हवामहे कविं कवीनां कविं कवीनां कवीनां कविं कविं कवीनामुपमस्रवस्तममुपमस्रवस्तमम् कवीनां कविं कविं कवीनामुपमस्रवस्तमम् कवीनामुपमस्रवस्तममुपमस्रवस्तमं कवीनां कवीनामुपमस्रवस्तमम् उपमस्रवस्तममित्युपमस्रवः तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठ राजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणस्पत आपते ब्रह्मणो ब्रह्मणस्पत आ पत आपते पत आनो न आपते पत आनः आनो न आनः शृण्वन् शृण्वन्न आनः शृण्वन् न शृण्वन् शृण्वन्नो न शृण्वन्नूतिभिरूतिभिः शृण्वन्नो न शृण्वन्नूतिभिः शृण्वन्नूतिभिरूतिभिः शृण्वन् शृण्वन्नूतिभिः सीदसीदोतिभिः शृण्वन् शृण्वन्नूतिभिः सीद ऊतिभिः सीदसीदोतिभिरूतिभिः सीदसाधनगुं साधनगुं सीदोतिभिरूतिभिः सीदसाधनम् ऊतिभिरुत्योतिभिः सीदसाधनगुं साधनगुं सीदसीदसाधनं साधनमिति साधनम्। ॐ श्रीमहागणाधिपतये नमः।